अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यद पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववारासि निसाकराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्यां दूरीकृतानं रविपत्तिताभ्याम् नमो नमः श्रीगुरुपादुकाभ्यां नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकासपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टततिप्रदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौलि व्रजरत्नकान्ति सरिद्विराजात् जषकण्यकाभ्याम् नृपत्वदाभ्याम् नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्क परम्पराभ्यां तापत्रया हीन्द्रखगेश्वराभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्याम् समादिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रीं स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्याम् स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां ध्रुतमोषदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्